भगवते वासुदेवाय श्रीमद्भागवत महापुराणं षष्ठाय स्कंध अथ दशमोऽध्यायः श्रीशुक उवाच इन्द्रमेवं समादिश्य भगवान् विश्वभावनः पश्यतामनिमेषाणां तत्रैवान्तर्दधे हरिः तथा वियाचितो देवैर् ऋषिराथर्वणो महान् मोदमान उवाचेदं प्रहसन्निव भारत अपि वृन्दारकायूयं न जानीथ शरीरिणां संस्थायां यस्त्वविद्रोः दुःसहश्चेतनापहः जिजीविषूणां जीवाना मात्मा प्रेष्ठ इहेप्सितः क उत्सहेत तं दातुं भिक्षमाणाय विष्णवे देवा ऊचुः किं नु तद्दुस्त्यजं ब्रह्मन् पुंसां भूतानुकम्पिनां भवद्विधानां महतां पुण्यश्लोकेड्यकर्मणां ननु स्वार्थपरो लोको न वेदपरसङ्कटम् यदि वेद न याचेत नेति नाह यदीश्वरः ऋषिर्वाच धर्मं वः श्रोतु कामेन यूयं मे प्रत्युदाहृता एष वः प्रियमात्मानं त्यजन्तं संत्यजाम्यहम् यो ध्रुवेणात्मनाथा न धर्मं न यशः पुमान् इहेतभूतदयया सशोच्यास्थावरैरपि एतावानव्ययो धर्मः पुण्यश्लोकैरुपासितः यो भूतशोकहर्षाभ्या मात्मा शोचति हृष्यति अहो दैन्यमहो कष्टं पारक्यैक्षणभङ्गुरैः यन्नोपकुर्यादस्वार्थैर्मर्त्याश्वज्ञातिविग्रहैः श्रीशुक उवाच एवं कृतभ्यवसितो दध्यङ्गाथर्वणस्तनुं परे भगवति ब्रह्मण् ड्यात्मानं सन्नयं जहौ यताक्षासु मनो बुद्धिस्तत्त्वदृग्ध्वस्तबन्धनः आस्थितः परमं योगं न देहं बुबुधे गतम् अथेन्द्रो वज्रमुद्यम्य निर्मितं विश्वकर्मणा मुनेः सूक्तिभिरुक्सिक्तो भगवत्तेजसान्वितः वृतो देवगणैः सर्वैर्गजेन्द्रो पर्यशोभत स्तूयमानो मुनिगणैः त्रैलोक्यं हर्षयन्निव वृत्रमभ्यद्रवक्षेत्तु मसुरानीकयूथपै पर्यस्तमोजसा राजन् क्रुद्धो रुद्र इवान्तकम् ततः सुराणामसुरै रणः परमदारुणः त्रेतामुखे नर्मदाया मभवत् प्रथमे युगे
रुद्रैर्वसुभिरादित्यै रश्विभ्यां पितृवह्निभिः मरुद्भिर्रिभुभिः साध्यैर्विश्वे देवैर्मरुत्पतिम् दृष्ट्वा वज्रधरं शक्रं रोचमानं स्वया श्रिया नाम्रश्यन्न सुरा राजन् मृधे वृत्रपुरः सराः नमुचे संबरो नर्वा द्विमूर्धारिषभोऽम्बरः हयग्रीवः संकुशिरा विप्रचित्तिरयो मुखः पुलोमा वृषपर्वा च प्रहेतिर्हेतिरुत्कलः दैतेयादानवायक्षा रक्षांसि च सहस्रशः सुमालिमालिप्रमुखाः कार्तस्वरपरिच्छदाः प्रतिषिद्धेन्द्रसेनाग्रं मृत्योरपि दुरासदम् अभ्यर्दयन्न संभ्रान्ताः सिंहनादेन दुर्मदा गदाभिः परिघैर्बाणैः प्रासमुद्गरतोमरैः शूलैः परश्वदैः खड्गैः शतघ्नीभिर्भुशुण्डिभिः सर्वतो वा किरन् शस्त्रैश्च विबुधर्षभान् न ते दृश्यन्त सञ्छन्ना सरजालैः समन्ततः पुङ्खानुपुङ्खपतितैर्ज्योतींषीव नभोघनैः न ते शस्त्रास्त्रवर्षौघा ह्यासीदुः सुरसैनिकान् छिन्ना सिद्धपथे देवैर्लघुहस्तैः सहस्रधा अथ छेडास्त्रशस्त्रौघा गिरिशृङ्गद्रुमोपलैः अभ्यवर्षन् सुरबलम् चिक्षिदुस्तांश्च पूर्ववत् तानक्षतान् स्वस्तिमतो निशाम्य शस्त्रास्त्रपूगैरथवृत्रनाथा द्रुमैर्दृशद्भिर्विविधाद्रिशृङ्गैरविक्षतांस्तत्र सुरीन्द्रसैनिकान् सर्वे प्रयासा अभवन् विमोघा कृता कृता देवगणेषु दैत्यै कृष्णानुकूले सुयथा महत्सु क्षुद्रैः प्रयुक्ता रुषतेरुक्षवाचः ते स्वप्रयासं वितथं निरीक्ष्य हरावभक्ता हतयोद्धदर्पा पलायनाया जिमुखे विसृज्य पतिं मनस्ते दधुरात्तसारा वृत्रोऽसुरास्ता ननुगान्मनस्वे प्रधावतः प्रे क्षबभास एतत् पलायितं प्रे क्षबलं च भग्नं
भयेन तीव्रेण विहस्य वीरः कालोपपन्नां रुचिरां मनस्विना मुवाच वाचं पुरुषप्रवीरः हि विप्रचित्ते नमुचे पुलोमन् मया नर्वन् छंबर मे श्रणुध्वं जातस्य मृत्युर् ध्रुव एष सर्वतः प्रतिक्रियाय शनचेह क्लृप्ता लोको यशश्चाथ ततो यदिह्यमुम् को नाम मृत्युं न व्रणीत युक्तं द्वौ सम्मता विह मृत्यो दुरापौ यद्ब्रह्म संधा रणयाजिताशो कलेवरं यो गरतो विजहियात् यदग्रणेर्भिः रसये निवृत्तः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितां षष्ठस्कन्धे इन्द्रवृत्तासुरुद्धवर्णनं नाम दशमोऽध्यायः। ॐ नमो भगवते वासुदेवाय। अगले वीडियो के लिए सब्सक्राइब करें। जय श्री कृष्ण।